देवता सार्वभौमा अखिलांडकोटि ब्रह्मांड नायका सपरिवारात्मका श्री वेदेश्वर स्वामिन् बहुपदात् उपनिषत् प्रिया उपनिषत् सेवा अवधारया। श्री गुरुभ्यो नमः। हरिः ओम्। सूर्य आत्मा जगतस्तस्तुषश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते सूर्याद्यज्ञः पर्जन्योऽन्नमात्मा नमस्ते आदित्य त्वमेव प्रत्यक्षं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षमृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमथर्वासि त्वमेव सर्वं छन्दोसि। आदित्याद् वायुर्जायते आदित्याद् भूमिर्जायते आदित्यादापो जायन्ते आदित्याद् ज्योतिर्जायन्ते आदित्याद् व्योमदिशो जायन्ते आदित्याद् देवा जायन्ते आदित्याद् वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपति असावादित्यो ब्रह्मा। हरिः ओम्।